नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे भवतां समेषां स्वागतमस्ति। अद्य 2000-तमः पाठः अस्ति। विगते पाठे त्रुफ त्रुम्फ हिंसार्थाः एतावत्पर्यन्तं धातवः रूपनिगदनेन सह प्रोक्ताः। ततः अग्रे अद्य पर्प इत्यादिं धातुम् आरभ्य केषाञ्चित् धातूनां रूपाणि निगद्यन्ते। अनेके धातवः एकत्र पठिताः सन्ति। ते सन्ति पर्प, रफ, रफि, अर्ब, पर्ब, लर्ब, बर्ब, मर्ब, कर्ब, खर्ब, गर्ब, शर्ब, शर्ब, चर्ब, गतौ। गत्यर्थकाः एते सर्वेपि धातवः सन्ति। 14 धातवः एकत्र सन्ति। तत्र आद्यः प्रथमान्तः। आद्यः अर्थात् पर्प धातुः। प्रथमान्तः अर्थात् पवर्गीय प्रथमः वर्णः पकारः, तदन्तः पकारान्तः। ततो द्वौ द्वितीयान्तौ। पर्प इत्यनन्तरं रफ, रफि एतौ द्वौ धातु फकारान्तौ वर्तेते। द्वितीयः अर्थात् पवर्ग द्वितीयः फकारः, तदन्तौ फकारान्तौ। तत 11 तृतीयान्ताः। अग्रे अर्ब इत्यारभ्य चर्ब पर्यन्तम् 11 धातवः सन्ति। ते पवर्ग तृतीयान्ताः बकारान्ताः सन्ति। एवं आहत्य 14 धातवः सन्ति। द्वितीय तृतीयौ मुक्त्वा सर्वे रोपधाः। द्वितीय तृतीयौ कौ स्तः? रफ, रफि एतौ रोपधौ न स्तः। रफ इत्यत्र उपधायाम् अकारः वर्तते। रफि धातौ इदित्वात् नुमागमे उपधायां नकारः, तस्य अनुस्वारे परसवर्णे मकारः भविष्यति। एतयोः धातुओः उपधायां रेफो नास्ति। एतौ विहाय अन्ये ये 12 धातवः सन्ति। प्रथमः पर्प, ततः अर्ब इत्यारभ्य चर्ब पर्यन्तम्। एते ये धातवः सन्ति 12 संख्यायां वर्तन्ते। तेषु सर्वेषु उपधायां रेफः वर्तते। अतः एते रोपधाः सन्ति। सर्वे रोपधाः। इदानीं रूपाणि वक्तव्यानि। प्रथमं यः धातुः वर्तते पर्प, तस्य लटि पर्पति, लिटि पपर्प, लुटि पर्पिता, लिटि पर्पिष्यति, लोटि पर्पतु, लङि अपर्पत्, विधिलिङि पर्पेत्, आशीर्लिङि पर्प्यात्, लुङि अपर्पीत्, लृङि अपर्पिष्यत्। ततः रफ धातुः अस्ति। आङ्ग्लभाषायां रफ शब्दः वर्तते। अस्मादेव धातोः सिद्ध्यति। रफ कार्यम् उच्यते। रफ धातोः रूपाणि लटि रफति, लिटि रराफ, रेफतुः रेफुः, रेफिथ रेफथुः, रेफ रराफ ररफ, रेफिव रेफिम, लुटि रफिता, लिटि रफिष्यति, लोटि रफतु, लङि अरफत्, विधिलिङि रफेत्, आशीर्लिङि रफ्यात्,
लुङि अराफीत अरफीत लृङि अरफिष्यात्। ततः रफि धातु अस्ति इदित् इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे मकारे रंप धातुर्जायते। तस्य रूपाणि लटि रंफति लिटि ररंफ ररंफतु ररंफुः लुटि रंफिता लिटि रंफिष्यति लोटि रंफतु लङि अरंफत विधिलिङि रंफेत हाशीर्लिङि रंफ्यात्। अत्र मकार लोपो न भवति यतोहि अयम् इदित् धातुः अस्ति। सूत्रे अनिदिताम् इति उक्तमस्ति। लुङि अरंफीत लृङि अरंफिष्यात्। अग्रे अर्ब धातुः अस्ति लटि अर्बति लिटि आनर्ब। अर्ब धातुः द्विहल् वर्तते अतः अभ्यासे अकारस्य अत आदेः इति दीर्घे कृते तस्मान् नुड् द्विहलः इति सूत्रेण धातोः नुडागमो भवति। नुडागमे कृते रूपाणि भवन्ति आनर्ब आनर्बतुः आनर्बुः आनर्बिथ आनर्बथुः आनर्ब आनर्ब आनर्बिव आनर्बिम। लुटि अर्बिता लिटि अर्बिष्यति लोटि अर्बतु लङि आर्बत् आडागमो भवति। आटश्च इति वृद्धिर्भवति। विधिलिङि अर्बेत् आशीर्लिङि अर्ब्यात् लुङि आर्बीत् लृङि आर्बिष्यात्। अर्ब इत्यतः अग्रे पर्ब पर्ब धातुः वर्तते। लटि पर्बति लिटि पपर्ब लुटि पर्बिता लिटि पर्बिष्यति लोटि पर्बतु लङि अपर्बत विधिलिङि पर्बेत आशीर्लिङि पर्ब्यात् लुङि अपर्बित लृङि अपर्बिष्यात्। ततः लर्ब धातुः लर्बति लटि लिटि ललर्ब लुटि लर्बिता लिटि लर्बिष्यति लोटि लर्बतु लङि अलर्बात् विधिलिङि लर्बेत् आशीर्लिङि लर्ब्यात् लुङि अलर्बीत् लृङि अलर्बिष्यात्। ततः बर्ब धातुः अस्ति लटि बर्बति लिटि बबर्ब लुटि बर्बिता लिटि बर्बिष्यति लोटि बर्बतु लङि अबर्बत विधिलिङि बर्बेत आशीर्लिङि बर्ब्यात् लुङि अबर्बित लृङि अबर्बिष्यात्। ततः मर्ब धातुः अस्ति लटि मर्बति लिटि ममर्ब लुटि मर्बिता लिटि मर्बिष्यति लोटि मर्बतु लङि अमर्बत विधिलिङि मर्बेत आशीर्लिङि मर्ब्यात् लुङि अमर्बीत लृङि अमर्बिष्यात्। अग्रे अस्ति कर्ब धातुः लटि कर्बति लिटि चकर्ब लुटि कर्बिता लिटि कर्बिष्यति लोटि कर्बतु लङि अकर्बत विधिलिङि कर्बेत आशीर्लिङि कर्ब्यात् लुङि अकर्बीत लृङि अकर्बिष्यात्। ततः खर्ब धातुः वर्तते लटि खर्बति लिटि चखर्ब लुटि खर्बिता लिटि खर्बिष्यति लोटि खर्बतु लङि अखर्बत विधिलिङि खर्बेत आशीर्लिङि खर्ब्यात् लुङि अखर्बीत लृङि अखर्बिष्यात्। ततः गर्भ धातुः लटि गर्भति लिटि जगर्भ लुटि गर्भिता लिटि गर्भिष्यति लोटि गर्भतु लङि अगर्भत विधिलिङि गर्भेत आशीर्लिङि गर्भ्यात् लुङि अगर्भित लृङि अगर्भिष्यात्। अस्मादेव धातोः निर्गतः शब्दः स्यात्। तत्रापि गतिर्भवत्येव नृत्यन्ति। शर्ब धातुः अस्ति तालव्यादिः अस्य रूपाणि लटि शर्बति लिटि शशर्ब लुटि शर्बिता लिटि शर्बिष्यति लोटि शर्बतु लङि अशर्बात् विधिलिङि शर्बेत
आशीर्लिंगी शर्ब्यात् लुंगी अशर्बीत लृंगी अशर्बिष्यत्। शर्व सोपदेशः धातुः अस्ति, धात्वादेशः सहसा इति मूर्धन्यस्य दन्त्यो भवति, अतः दन्त्यादिर्धातुः भवति। लटि सर्बति लिटि ससर्ब लुटि सर्बिता लिटि सर्बिष्यति लोटि सर्बतु लंगी असर्बात् विधिलिंगी सर्बेत आशीर्लिंगी सर्ब्यात् लुंगी असर्बीत लिंगी असर्बिष्यत्। ततः चर्ब धातुः अस्ति, चर्वणम् अस्मात् धातोः चर्वित चर्वणं भवति। चर्वन्ति भुक्तम् अन्नं मुखे स्थाप्य सुस्थाप्य चर्वन्ति जनाः। मुखे स्थापयित्वा संस्थाप्य वा सम्यक्तया प्रथमं चर्वन्ति ततः निगीरन्ति। सम्यक् अचर्वयित्वा निगरणं न विधेयम्। स्वास्थ्यरक्षायै सम्यक् चर्वयित्वैव निगरणं विधेयम्। लटि चर्बति लिटि चर्ब लुटि चर्बिता लृटि चर्बिष्यति लोटि चर्बतु लंगी अचर्बात् विधिलिंगी चर्बेत आशीर्लिंगी चर्ब्यात् लुंगी अचर्बीत लृंगी अचर्बिष्यत्। आद्या प्रथमान्तः इत्यादि इत्यादि पंक्तिस्तु व्याख्यातैव। कानिचित् रूपाणि अपि अत्र ग्रन्थे लिखितानि। पर्वति पपर्व पर्प धातोः, रफति रफ धातोः, रंफति रंफ धातोः, रफि धातोः इदित्वात् नुमि रंफ भवति। अर्ब धातोः अर्बति लटि अनर्ब लिटि एवं एव लटि रूपाणि सन्ति पर्वति लर्बति बर्बति पवर्गादिरयम् अयं बर्ब धातुः। अन्त्यः अपि पवर्गीयः बकारः आदिरपि पवर्गीयः बकारः। वकारादिः इति भ्रमो मा भूत् इत्येतदर्थं स्पष्टीकृतम्। मर्ब धातोः मर्बति कर्ब धातोः कर्बति खर्ब धातोः खर्बति गर्भ धातोः गर्भति शर्व धातोः सर्बति शर्व धातोः सर्बति चर्ब धातोः चर्बति। एते चतुर्दश धातवः उक्ताः। अग्रे कुबि आच्छादने आच्छादने अर्थे कुबि धातुः वर्तते। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे कुंभ धातुर्भवति। अस्य धातोः रूपाणि लटि कुंभति लिटि चुकुंब लुटि कुंभिता लृटि कुंभिष्यति लोटि कुंभतु लंगी अकुंभत विधिलिंगी कुंभेत आशीर्लिंगी कुंभ्यात् नलोपो न लुंगी अकुंभित लिंगी अकुंभिष्यात्। लुबि तुबि अर्दने द्वौ धातु अर्दने अर्थे वर्तेते। अर्ध धातु आरंभे एव गतः वादौ एव अर्ध धातु गतः तस्य अर्थः अस्ति अर्ध गतौ याचने च अर्थद्वयम्। गतिः अपि अर्थः याचनम् अपि अर्थः। तयोः एव अर्थयोः एतौ धातु वर्तेते। कौ लुबि तुबि इति त्वात्नुमागमे लुम्ब तुम्ब भवति। लुम्ब धातोः रूपाणि लटि लुम्बति लिटि लुलुम्ब लुटि लुम्बिता लिटि लुम्बिष्यति लोटि लुम्बतु लंगी अलुम्बत विधिलिंगी लुम्बेत आशीर्लिंगी लुम्ब्यात् बलोपो न भवति। लुंगी अलुम्बित लिंगी अलुम्बिष्यात्। एवमेव तुबि धातोः रूपाणि लटि तुम्बति लिटि तुतुम्ब लुटि तुम्बिता लिटि तुम्बिष्यति लोटि तुम्बतु लंगी अतुम्बत विधिलिंगी तुम्बेत आशीर्लिंगी तुम्ब्यात् लुंगी अतुम्बित लिंगी अतुम्बिष्यात्। लुम्बति तुम्बति इति रूपम् उक्तम्। चुबि वक्त्र संयोगे वक्त्रम मुखम
तेन संयोगः वक्त्र संयोगः चुम्बनम। चुम्बने अर्थे अयम धातु वर्तते इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे चुम्ब धातुर्भवति। लटि चुम्बति, लिटि चुचुम्ब, लुटि चुम्बिता, लिटि चुम्बिष्यति, लोटि चुम्बतु, लङि अचुम्बत, विधिलिंगि चुम्बेत, आशीर्लिंगि चुम्ब्यात्, लुङि अचुम्बीत, लृङि अचुम्बिष्यात्। चुम्बकः अपि। चुम्बति इति चुम्बकः। चुम्बति। श्रीभू श्रीम्भू हिंसार्थौ, हिंसायां द्वौ धातु वर्तेते। प्रथमः ऋदुग्धः, द्वितीयः मोपधः। उभयोः अपि उकारस्य ह्रस्वस्य इत्संज्ञा वर्तते। श्रीभ धातोः लघुपधत्वात् उपधा गुणो भविष्यति। ऋकारस्य गुणे रपरत्वे सर्भ इति रूपं भवति। अतः अस्य धातोः लटि रूपं भवति सर्भति, लिटि ससर्भ, लुटि सर्भिता, लिटि सर्भिष्यति, लोटि सर्भतु, लङि असर्भात्, विधिलिंगि सर्भेत, आशीर्लिंगि श्रिभ्यात्, श्रिभ्यात्, सर्भ्यात् नहीं, गुणो न भवति यासुतः कित्वात् गुणाभावे श्रिभ्यात् इति रूपम्। लुङि असर्भीत, लृङि असर्भिष्यात्। केवलम् आशीर्लिंगि गुणो न भवति, अन्यत्र सर्वत्र गुणो भवति। श्रिम्भ धातोः रूपाणि लटि श्रिम्भति, लिटि सश्रिम्भ, लुटि श्रिम्भिता, लिटि श्रिम्भिष्यति, लोटि श्रिम्भतु, लङि अश्रिम्भत, विधिलिंगि श्रिम्भेत, आशीर्लिंगि श्रिभ्यात्, अस्यापि श्रिभ्यात्। श्रिभु धातोः अपि श्रिभ्यात्, श्रिम्भु धातोः अपि श्रिभ्यात्। अयम् इदित नास्ति, अनिदित वर्तते। अतः यासुति परे अस्य उपधाभूतस्य नकारस्य लोपो भवति। लुङि अश्रिम्भीत, लृङि अश्रिम्भिष्यात्। सर्भति श्रिभ धातोः रूपं, ससर्भ लिटि रूपं, सर्भिता लुटि रूपं, अग्रे श्रिम्भति श्रिम्भ धातोः लटि सश्रिम्भ लिटि, श्रिभ्यात् लिखितं वर्तते आशीर्लिंगि श्रिम्भ धातु। शिभु शिम्भु इत्येके अन्य आचार्याः वदन्ति यत् श्रीभु श्रिम्भु अनयोः स्थाने शिभु शिम्भु एतौ धातु वर्तेते। उभावपि सोपदेशौ। शिव धातु लघुपदः उपधा गुणो भवति, इकारस्य गुणे कृते एकारो भवति। अतः शिभु धातोः रूपाणि लटि शेभति, लिटि शिशेभ, शिशिभतु, शिशिभुः। अभ्यासात् परस्य सकारस्य षत्वं भविष्यति। आदेश प्रत्ययो इन वर्तते अभ्यासे इकारः, तस्मात् परः आदेश रूपः सकारः, तस्य सकारस्य मूर्धन्यो भवति। शिशेभ शिशिभतु शिशिभुः, शिशेभिथ शिशिभतु शिशिभ, शिशेभ शिशिभिव शिशिभिः। लुटि सेभिता, लिटि सेभिष्यति, लोटि सेभतु, लङि अशेभत, विधिलिंगि सेभेत, आशीर्लिंगि सिभ्यात्, लुङि असेभीत, लृङि असेभिष्यात्। सिंभ धातोः लटि सिंभति, लिटि सिसिंभ, लुटि सिंभिता, लिटि सिंभिष्यति, लोटि सिंभतु, लङि असिंभत, विधिलिंगि सिंभेत, आशीर्लिंगि सिभ्यात्। अत्रापि द्वयोः धातुओः आशीर्लिंगि समानं रूपम्। लुङि असिंभीत, लृङि असिंभिष्यात्। सेभति सिंभति लटि रूपे उक्ते। शुभ शुंभ भाषणे
भाषणे अर्थे वर्तेते एतौ धातु शुभ धातु लघुपदः शुम्भ धातु मोपदः शुभ धातु रूपाणि लटि शोभति शोभति अर्थात भाषते शोभति द्योतनार्थकस्तु आत्मनेपदी वर्तते अयं परस्मैपदी भाषणे अर्थे वर्तते केचन वदन्ति भाषणे इत्येके भाषणे दीप्तौ अपि अयं धातु भवितुमर्हति लटि शोभति लिटि शुशोभा शुशुभतु शुशुभुः लुटि शोभिता लृटि शोभिष्यति लोटि शोभतु लङि अशोभत विधिलिंगि शोभेत आशीर्लिंगि शुभ्यात् लुङि अशोभित लृङि अशोभिष्यत् शुम्भ धातोः लटि शुम्भति लिटि शुशुम्भ लुटि शुम्भिता लृटि शुम्भिष्यति लोटि शुम्भतु लङि अशुम्भत विधिलिंगि शुम्भेत आशीर्लिंगि शुभ्यात् आशीर्लिंगि द्वयोः रूपं समानम् लुङि अशुम्भित लृङि अशुम्भिष्यात् भाषणे भाषणे दीप्तौ इति एके आचार्याः वदन्ति हिंसायाम् इति अन्ये केचन वदन्ति एतौ धातु हिंसार्थकौ वर्तेते अथ अनुनासिकान्ताः अग्रे ये धातवः कथ्यन्ते ते अनुनासिकान्ताः सन्ति णकारान्ताः नकारान्ताः मकारान्ताः एवमेव तत्र णकारान्ताः प्रथमम् उक्ताः सन्ति तत्र कम्यन्ताः अनुदात्तेतो दश आरंभे दश धातवः के सन्ति दश धातवः घिणि घुणि घृणि इत्यारभ्य कम धातु पर्यन्तं कमुकान्तौ इत्येतदन्ताः ये दश धातवः सन्ति ते अनुदात्तेतः सन्ति अथवा अतः अनुदात्तेत्वात् आत्मनेपदिनः सन्ति अग्रे परस्मैपदिनः भविष्यन्ति घिणि घुणि घृणि ग्रहणे ग्रहणे आदाने अर्थे एते त्रयः धातवः सन्ति त्रयः अपि इदितः सन्ति इदित्वात् नुम् भवति नुमः नकारस्य किं भवति नुमः नकारस्य किं भविष्यति घिणि धातुः इदित् अस्ति इदित्वात् घिणः नुमागमो भवति घिनण अत्र नकारस्य किं भविष्यति अनुस्वारः भविष्यति अनुस्वारः भविष्यति कस्मात् न भविष्यति अनुस्वारः कस्मात् कारणात् न भविष्यति घिनण इत्यत्र नकारस्य अनुस्वारः कथं न भवति केन भवति नकारस्य अनुस्वारः नकारस्य अनुस्वारः नकारस्य मोनुस्वारः इत्यनेन तु पदान्तस्य मकारस्य भवति अयं तु अपदान्तः नकारः वर्तते नश्चापदान्तस्य झलि झलि परतः भवति अत्र झल् परो नास्ति परः अस्ति णकारः स झल् नास्ति यमङ्गलनं पूर्वं गच्छति पश्चात् झभ घट ध आगच्छति णकारस्य झल्त्वा भावात् तस्मिन् परे नकारस्य अनुस्वारो न भवति ततः किं भवति णकारः टवर्गः तद्योगे तवर्गस्य नकारस्य ष्टुना ष्टुः इति ष्टुत्वं भवति ष्टुत्वेन नकारस्य णकारो भवति त्रिषु अपि धातुषु नुमः नकारस्य ष्टुत्वं भवति नकारस्य ष्टुत्वं णकारो भवति अतः प्रथमः घृण् धातुः जातः घृण् धातोः रूपाणि आत्मनेपदे वक्तव्यानि लटि घृण्णते लिटि जिघृण्णे लुटि घृण्णिता लिटि घृण्णिष्यते लोटि घृण्णताम् लङि अघृण्णत विधिलिंगि घृण्णेत आशीर्लिंगि घृण्णिशिष्ट लुङि
अघिर्निष्ट लृङि अघिर्निष्यत। हिंदी भाषायां घिन भवति घृणा यद् दृष्ट्वा मनसि घृणा उत्पद्यते तदर्थम् उच्यते घिन। अत्र तु एते धातवः आदानार्थकाः उक्ताः ग्रहणार्थकाः। एवमेव घुणि धातोः यदित्वात् नुमि नकारस्य ष्टुत्वे घूर्ण धातोः रूपाणि लटि घूर्णते लिटि जुघूर्णे लुटि घूर्णिता लृटि घूर्णिष्यते लोटि घूर्णतां लङि अघूर्णत विधिलिङि घूर्णेत आशीर्लिङि घूर्णिशिष्ट लुङि अघूर्णिष्ट लृङि अघूर्णिष्यत। तथैव घृणि धातोः लटि घृण्णते लिटि जघृण्णे अभ्यासे ऋकारस्य वृद्धत्वे रप्रत्वे घ इति अवशिष्यते अलादिशेषे कृते तस्य जस्त्वेन गकारो भवति। गकारस्य कुहोस्तु इति चित्वं जकारो भवति। किं रूपं भवति? जघृण्णे। घृणि धातोः लिटि जघृण्णे इति रूपं। लुटि घृण्णिता लृटि घृणिष्यते लोटि घृण्णतां लङि अघृण्णत विधिलिङि घृण्येत आशीर्लिङि घृण्यशिष्ट लुङि अघृण्यष्ट लृङि अघृण्यष्यत। नुम ष्टुत्वं लिखितमपि स्वयं ग्रंथकारेण त्रिषु धातुषु इदित्वात् नुमागमे नकारस्य जलपर्कत्वाभावेन अनुस्वाराभावे ष्टुत्वेन अणकारो भवति। घिण्णते जिघिण्णे प्रथमस्य धातुः घूर्णते जुघूर्णे द्वितीयस्य गृह्णते जगृह्णे तृतीयस्य रूपाणि उक्तानि। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।